ओं नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् अयोध्याकाण्डं चतुर्दशाधिकशततमः सर्गः। अयोध्याप्रवेशः। स्निग्धगम्भीरघोषेण स्यन्दनेनोपयान् प्रभुः अयोध्यां भरतक्षिप्रं प्रविवेश महायशाः। पिटालोलूकचरिताम् आलीन नरवारणां तिमिराभ्याहतां कालीम् अप्रकाशां निशामिव। राहुशत्रो प्रियां पत्नीं श्रियाव्रज्वलितप्रभां ग्रहेणाभ्युदितेनैकां रोहिणीमिव पीडिताम् अनिलोक्षुप्तसलिलां कर्मोत्तप्तविहङ्गमां लीनमीनजशग्राहां गृशां गिरिनदीमिव विधूमामिव हेमाभाम् अध्वराग्ने समुत्थितां हविरभ्युक्षितां पश्चात् शिखां प्रविलयं गदां विध्वस्तकवचां रुग्ण गजवाजिरथध्वजां हतप्रवीरामापन्नां चमूमिव महाहवे सपेणां सस्वनां भूत्वा सागरस्य समुत्थितां प्रशान्तमारुदोद्धूतां जलोर्मिमिव निस्वनां त्यक्तां यज्ञायुतैः सर्वैः अभिरूपैश्च याजकैः सुत्या काले विनिर्वृत्ते वेदिं गदरवामिव गोष्ठमध्ये स्थितामार्ताम् अचरन्तीं तृणं नवं गोवृषेण परित्यक्तां गवां पत्नीमिवोत्सुकां प्रभाकराद्यैः सुस्निग्धैः प्रज्वलद्भिरिवोत्तमैः वियुक्ता मणिभिर्जात्यैः नवामुक्तावलीमिव सहसा चलितां स्थानान् महीं पुण्यक्षयाद् गदां संहृदद्युतिविस्तारां तारामिव दिवच्युतां पुष्पनद्दां वसन्तात्ते मत्तभ्रमरणादिदां धृतदावाग्निविप्लुष्टां क्लान्तां वनलतामिव सम्मूढनिगमां स्तब्धां संक्षिप्तविपनापणां प्रच्छन्न शशिनक्षत्रां यामिवाम्बुधरैर्वृतां क्षीणपानोत्तमैर्भिन्नैः शरावैरभिसंवृतां गदशौण्डामिव ध्वस्तां पानभूमिम संस्कृतां वृग्नभूमिदलां निम्नां वृग्नपात्रैः समावृताम् उपयुक्तोदकां भग्नां प्रपां निपतितामिव विपुलां विततां चैव युक्तपाशां तरस्विनां भूमौ बाणैर्विनिष्कृतां पतितां ज्यामिवायुधान् सहसा युद्धशौण्डेन हयारोहेण वाहितां निक्षिप्त पाण्डामुत्सृष्टां किशोरीमिव दुर्बलां शुष्कतो या महामत्स्यैः कूर्मैश्च बहुभिर्वृतां प्रभिन्नतटविस्तीर्णां वापीमिव हृतोत्पलां पुरुषस्य प्रहृष्टस्य प्रतिक्षिप्तानुलेपनां सन्तप्तामिव शोकेन गात्रयष्टिमभूषणां प्रावृषि प्रविगाढायां प्रविष्टस्याभ्रमण्डलं प्रच्छन्नां नीलजीमूतैः भास्करस्य प्रभामिव निकतां प्रतिसैन्येन बडभामिव पालितां भरतस्तु रथस्थः सन् श्रीमान् दशरथात्मजः वाहयन्तं रथं श्रेष्ठं सारथिं वाक्यमब्रवीत् किं नु कल्वद्य गम्भीरः मूर्छितो न निशम्यते यथा पुरमयोध्यायां गीतवादित्रनिस्वनः वारुणी मदगन्धश्च माल्यगन्धश्च मूर्छितः दूपिता गरुगन्धश्च न प्रवादि समन्ततः यानप्रवरघोषश्च स्निग्धश्च हयनिस्वनः प्रमत्तगजनादश्च महां च रथनिस्वनः नेदानीं श्रूयते पुर्याम् अस्यां रामे विवासिते चन्दना गरुगन्धा च महार्हा च नवस्रजः
गते हि रामे तरुणाः सन्तप्ता नोपभुञ्जते बहिर्यात्रां न गच्छन्ति चित्रमाल्यधरा नराः नोत्सवा सम्प्रवर्तन्ते रामशोकार्तिते पुरे सह नूनं मम भ्रात्रा पुरस्यास्यद्युतिर्गता न हि राजद्ययोध्येयं सासारे वार्जुनीक्षभा गदानु खलु मे भ्राता महोत्सव इवागदः जनयिष्यद्ययोध्यायां हर्षं ग्रीष्म इवाम्बुदः तरुणैश्चारुवेषैश्च नरैरुन्नतकामिभिः सम्पदद्भिरयोध्यायां नाभिबान्धि महापताः एवं बहुविधं जल्पन् विवेश वसतिं पितुः तेन हीनां नरेन्द्रेण सिंहहीनां गुहामिव तदा तदन्तःपुरमुज्जितप्रभं सुसैरिवो सृष्टमभास्करं दिनं निरीक्ष्य सर्वं तु विविक्तमात्मवान् मुमोच्च बाष्पं भरतः सुदुःखितः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे अयोध्याप्रवेशो नाम चतुर्दशाधिकशततमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।